रत्नैकल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाती चम्पकबिल्ब्वपत्र रचितम् च धूपं तथा दीपम् देवदयानिधे दे पशुपते हृत्कल्पितम् गृह्यता सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाखानामयुतम् जलं रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बोलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकञ्च आदर्शकम् निर्मलम् वीणाभेरिमृदङ्गकाहलकल गीतञ्च नृत्यं तथा साष्टाङ्गम् प्रणति स्तुतिर्बहुविधाः क्येतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाङ्गृहाण प्रभो आत्मा त्वम् गिरिजामतिः सहचराः प्राणशरीरं गृहम् पूजादे विषयो बभोगरचना निद्रासमाधिस्थितिः सञ्चारपदयो प्रदक्षिणविधिः स्तोत्राणि सरोवा कर्म करोमि तत्तदखिलम् शम्भोतवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो